ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇದು ಶ್ರಾವಣ ಮಾಸದ ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಗುರುವಾರ. ಯಾಕಂದ್ರೆ ಇವತ್ತು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿಯಾದ ಅಷ್ಟಮಿ ತಿಥಿ ಬಂದಿದೆ. ಗುರುವಾರದ ದಿನವು ಶ್ರೀ ವಿಷ್ಣು ದೇವರನ್ನು ಆರಾಧಿಸುವ ದಿನ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ವೇದಾಂತ ದೇಶಿಕರು ಬರೆದಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಕೇಳಿದ್ರೆ ಅಥವಾ ಜಪಿಸಿದ್ರೆ ಸಂಕಟದ ಕಾಲದಲ್ಲಿ ತಕ್ಷಣ ರಕ್ಷಣೆ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಇದನ್ನು ಮಂತ್ರದಲ್ಲಿ ತ್ವರಿತ ಎಂದು ಹೇಳಲಾಗಿದೆ. ಗ್ರಹಬಾಧೆಯಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ, ಕಾಮಿತ ಫಲಗಳು ಲಭಿಸುತ್ತವೆ, ಸಾಲದ ಬಾಧೆ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಹಣಕಾಸಿನ ಸಮಸ್ಯೆಯೂ ಕೂಡ ದೂರವಾಗುತ್ತದೆ. ಜೊತೆಗೆ ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಆಶೀರ್ವಾದ ದೊರೆಯುತ್ತದೆ, ಮಂಗಳಕರ ಫಲಗಳು ದೊರೆಯುತ್ತವೆ, ಆನಂದಮಯ ಜೀವನ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳು ನಾಶವಾಗುತ್ತವೆ. ಸಾಮಾನ್ಯವಾಗಿ ಶ್ರೀ ವಿಷ್ಣು ದೇವರು ಚತುರ್ಭುಜ ರೂಪದಲ್ಲಿ ಕಾಣಿಸ್ತಾರೆ. ಆದ್ರೆ ಶ್ರೀ ವಿಷ್ಣು ದೇವರ ಅಷ್ಟಭುಜ ರೂಪವೂ ಇದೆ. ಶ್ರೀ ವಿಷ್ಣು ದೇವರು ಈ ರೂಪದಲ್ಲಿ ಭಕ್ತರನ್ನು ರಕ್ಷಿಸ್ತಾರೆ. ಈ ರೂಪದಲ್ಲಿ ಶ್ರೀ ವಿಷ್ಣು ದೇವರು ಶ್ರೇಷ್ಠ ಶಕ್ತಿ ಮತ್ತು ಭಕ್ತರಿಗಾಗಿ ತಮ್ಮ ಮಮಕಾರವನ್ನು ಪ್ರತಿನಿಧಿಸ್ತಾರೆ. ಕೆಲವರು ಈ ರೂಪವನ್ನೇ ಮಹಾವಿಷ್ಣು ದೇವರು ಎಂದು ಕರೆಯುತ್ತಾರೆ. ಹಿಂದಿನ ವಿಡಿಯೋದಲ್ಲಿ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಸಪ್ತಗಿರಿಯಲ್ಲಿ ವೆಂಕಟರಮಣ ದೇವರು ನೆಲೆಸಿರುವ ಗಿರಿಯ ಹೆಸರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಎ ವೆಂಕಟಾದ್ರಿ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ವಿಲಾಸಿನಿ ಸ್ವಾಮಿ. ವಿಲಾಸಿನಿ ಸ್ವಾಮಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಅಷ್ಟಭುಜ ವಿಷ್ಣುದೇವರ ಪ್ರಸಿದ್ಧ ದೇವಾಲಯ ಎಲ್ಲಿದೆ? ಎ ತಿರುಪತಿಯಲ್ಲಿ, ಬಿ ಕಾಂಚೀಪುರದಲ್ಲಿ, ಸಿ ಮಥುರೆಯಲ್ಲಿ, ಡಿ ಉಡುಪಿಯಲ್ಲಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಅಷ್ಟಭುಜ ವಿಷ್ಣು ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಶ್ರೀ ವಿಷ್ಣು ದೇವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. गजेन्द्र रक्षा त्वरितं भवन्तं ग्राहैरिवाहं विषयैर्विकृष्टः अपारविज्ञानदयानभावमाप्तं सतामष्टभुजं प्रपद्ये। गजेन्द्र रक्षा त्वरितं भवन्तं ग्राहैरिवाहं विषयैर्विकृष्टः अपारविज्ञानदयानभावमाप्तं सतामष्टभुजं प्रपद्ये। गजेन्द्र रक्षा त्वरितं भवन्तं ग्राहैरिवाहं विषयैर्विकृष्टः अपारविज्ञानदयानभावमाप्तं सतामष्टभुजं प्रपद्ये। गजेन्द्र रक्षा त्वरितं भवन्तं ग्राहैरिवाहं विषयैर्विकृष्टः अपारविज्ञानदयानभावमाप्तं सतामष्टभुजं प्रपद्ये। गजेन्द्र रक्षा त्वरितं भवन्तं ग्राहैरिवाहं विषयैर्विकृष्टः अपारविज्ञानदयानभावमाप्तं सतामष्टभुजं प्रपद्ये। गजेन्द्र रक्षा त्वरितं भवन्तं ग्राहैरिवाहं विषयैर्विकृष्टः अपारविज्ञानदयानभावमाप्तं सतामष्टभुजं प्रपद्ये। गजेन्द्र रक्षा त्वरितं भवन्तं ग्राहैरिवाहं विषयैर्विकृष्टः अपारविज्ञानदयानभावमाप्तं सतामष्टभुजं प्रपद्ये। गजेन्द्ररक्षा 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 त्वरितं भवन्तं ग्राहैरिवाहं विषयैर्विकृष्टः। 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 अपारविज्ञानदयानभावमाप्तं सतामष्टभुजं प्रपद्ये। गजेन्द्ररक्षा त्वरितं भवन्तं ग्राहैरिवाहं विषयैर्विकृष्टः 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 अपारविज्ञानदयानभावमाप्तं सतामष्टभुजं प्रपद्ये।